श्रीमात्रे नमः अन्दकी नमस्कारं कवचम् मृतसञ्जीवनकवचम् एवमाराजगौरीशं देवं मृत्युं जयेश्वरं मृतसञ्जीवनं नाम्ना कवचं प्रजपेत् सदां सारात् सारातरं पुण्यं गुह्यात् गुह्यातरं गुह्यात शुभं महादेवस्य कवचं मृतसञ्जीवनामकं समहीतामना भूत्वा शृणुष्व कवचं शुभं श्रुत्वैतव्यकवचं रहस्यं कुरु सर्वदा वराभयकरो यच्छ्वा सर्वदेवानिशीवितः जयो महादेवः प्राच्यां मां पातु सर्वदा दधानशक्तिमाभायं त्रिमुखं षड्भुजाः प्रभुः सदाशिवोऽग्निरूपी माम् आग्नेयां पातु सर्वथा अष्टादशभुजोपेतो दण्डाभयाकरो विभुः मायारूपी महादेवो दक्षिणस्यं सदावधु खड्गाभयकरो धीरो रक्षो घनासेवितः रक्षोरूपी महेशो मां नैरुच्यां सर्वधावतु पाशाभयाबुचः सर्वा रत्नकरानिषेवितः वरुणात्मा महादेवः पश्चिमेमां सधावतु करहा, प्राणनायकः सर्वदा गतिः वायव्यं मारुदात्मां शङ्करः पातु सर्वदा शङ्खाभयाकरस्तो मां नायकः परमेश्वरः सर्वात्मन्तरदिग्धाके पातु मां शङ्करः प्रभुः शूलाभयकरः सर्वविद्यानाम् अतिनायकः ईशानात्मा तदैशान्यं पातु मां परमेश्वरः ऊर्ध्वा भागे ब्रह्मरूपी विष्मात्मतः सदावतु शिरोमे शङ्करः पातु ललाटं चन्द्रशेखरः भ्रूमज्यं सर्वलोकेशः त्रिनेत्रो लोचनेऽवतु भ्रूयुग्मं गिरीशः पातु कर्णौ पातु महेश्वरः नासिकं मे महादेव ओष्टौ पातु ऋषध्वजः मे दक्षिणामूर्तिः दान्तान् मे गिरीशोऽवतु जयो मुखं पातु कण्ठं मे नागभूषणः पिनाकी मत्करौ पातु त्रिशूलीहृदयं मम पञ्चवक्रः स्थानौ पातु उदरं जगदीश्वरः नाभिं पातु विरूपाक्षः पार्श्वे मे पार्वतीपतिः घटिद्वयं गिरीशो मे पृष्टं मे प्रमादाधिपः गुह्यं महेश्वरः पातु मामे रूपातु भैरवः जानुनी मे जगद्धर्ता जङ्घे मे जगदाम्बिका पादो मे सततं पातु लोकवन्द्यः सदाशिवः गिरीशः पातु मे भार्यं भवः पातु सुतान्म जयो मामयुष्यं चित्तं मे गणनायकः सर्वाङ्गं मे सदा पातु कालाकालः सदाशिवः एतद्धे कवचं पुण्यं देवतानां च दुर्लभाम् मृतसञ्जीवनं नाम्नां महादेवेन कीर्तितां सहस्रवर्तानां चास्य पुरच्चरणमीलितं ह्यटेत्सूनुयान्नित्यं श्रवयेत्सुसमाहितः अकालमृत्युं निक्षित्य सदायुष्यां समर्चित्ये हस्ते नाभावायदासृष्ट्या वृतां सञ्जीवयात्यसौ आधायो व्याधया नाभावन्ति कदाचना कालमृत्युमपि प्राप्तम् असौ चयति सर्वदा अनिमादिगुणैश्वर्यं लभते मानवोत्तमः युद्धारम्भे पठित्वेदम् अष्टाविंशतिवारकं युद्धमध्ये स्थितः शत्रुः सत्यः सर्वै नादृश्यते नाब्रह्मादीनि चाष्ट्राणि क्षयं कुर्वन्ति तस्य वै विजयं लभते देवा युद्धमध्येऽपि सर्वथा प्रातरुद्धाय सततं यप्पटेत्कवचं शुभम् अक्षयं लभते सौख्यम् इह लोके परात्र च सर्वव्याधिविनिर्मिुक्तः सर्वरोगाविवर्जितः अचरामरनो भूत्वा सदा षोडशवर्षिकः विचारतिः अखिलान् लोकान् प्राप्त्या भोगान् च दुर्लभान् तस्मदिधं महागोप्यं कवचं समुदाहृतां मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभम् मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभम् శ్రిమా త్రి